योगः प्राणायामं చేయండి ఓం భవః భవః ఓం సవః ఓం మహః ఓం జరః ఓం తపః ఓం సత్యం ఓం తచ్చరిదర్వరేణ్యం భర్గో దేవస్య ధీమహి శ్రీరంగస్య ఉత్తరే ప్రదేశే శ్రీకృష్ణ గోదావరియోర్మదేశే భగవద్భాగవతాచార్యతస్మిన్ వర్ధమానస్య వ్యవహారిక చాంద్రమాణేన శ్రీ ప్రభవాది ఋతు సంవత్సరానామధ్యే శ్రీ విశ్వావసు నామ సంవత్సరే దక్షిణాయనే శరదృతో ఆశ్వీజమాసే శుక్లపక్షే అధ్యాం ధీర్యాం విజయ అభయ तेन सहस्रधारां प्राजापत्यं पवित्रं महापुनारधामस्वस्य वनस्वनेच्या यमो राजा प्रवणापि पुनातमा जातवेधामोदयत्या कलशोपरि हस्तं निधाय कलशं మీద చేయబోనించండి कलशोपरि हस्तं निधाय कलशस्य मुखे विष्णुः कंठे रुद्रस्व अंधैस्तथहिता सर्वे कलशाः समाश्रिताः ओम पवित्रे वनशिष्यते उद्धैर्यज्ञेषु वर्तते आपो वा इदं सर्वं विश्वाभूतान्याप प्राणावाप पशवाप अन्नमाप अमृतमाप सम्राडाप विराडाप स्वराडाप चिन्तिं गुरु अयन्तु कलशोदनद्रव्येन पूजाद्रव्याणि दैवम् आत्मानं सर्वं सम्प्रोक्ष्य सावायन्नुचे जन्मनार्दय पावका अग्नि आवाहित श्री महागणाधिपतये नमः हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारिकेन स्नानं मणि ఒక మూడు సార్లు నిలచండి ఓం నమో ప్రాణపతయే నమః ధనపతయే నమః ప్రమథపతయే నమస్తే అస్తులంబోదరాయ ఏకదంతాయ విఘ్నవినాశినే శివసుదాయ శ్రీవరదమూర్తయే नमो नमः स्नानानन्तरं शुद्धाचमनीयं समर्पयामि समर्पिंचंడి हरिद्राचूर्णं कुङ्कुमविलेपनं समर्पयामि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् तथा पुष्पैः पूजयामि పూరేకులతోని అర్చిస్తూ ఉండండి పువ్వు తీసుకొని పూరేకులతోటి శ్రీ గణేశాయ నమః అంటూ అర్చిస్తూ ఉండాలి ओम सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णिकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हेरम्बाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः ओम श्री महागणाधिपतये नमः पुष्पाक्षराणि समर्पयामि धूपम् आग्रापयामि ओम ध्यानं निवारयन्ति प्राणवदाय ध्यानमग्निं हरिं मन्त्राः वनस्पत्य भवे दिवेनानन्दे प्रत्यक्षदीपं दर्शयामि समर्पयामि पंडनं वेदयेंడి अत्रावस्ति स्वाहा ओम स्वाहा मध्ये मध्ये पानीयं समर्पयामि मदिलिदलि मध्ये मध्ये पानीयं समर्पयामि उत्तराभोजनं समर्पयामि उत्तराभोजनं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलादम् अक्षतान् समर्पयामि आनन्दीतमङ्गलनिराजनदीपम् मोधाकरातमोदकं सदा विमुक्तिसाधकं कलाधराशिलोकरक्षकम् अनायकैकनायकं विनातिदेभ्यदैत्यकं नताशुभाशुनाशकं गणेश जय गणेश रक्ष मां जय गणेश पाहि मां जय गणेश रक्ष मां नतेतरातिभीकरं नभोऽपितार्कभास्वरं हमासुरानिरज्जरं नतादिलापदुर्धरं सुरेश्वरं निधि जय गणेश पाहि मां जय गणेश रक्ष मां जय गणेश पाहि मां जय गणेश रक्ष मां आनन्दीतमङ्गलनिराजनदीपं दर्शयामि
प्रार्थनापूर्वक नमस्कारान् समर्पयामि। आय शरीराणि दक्ष्याते कपदे द्विपदी चतुष्पदे अष्टापदे नवपदे पदोवशे सहस्राक्षर परमे व्योमन् ह्रीकारः वन्दे पुस्तकपाशमङ्कुशधरां सद्घोषितामुज्ज्वलां त्वां गौरी त्रिपुरात्परकलां श्रीचक्रसञ्चारिणीम् ॐ ऐं ह्रीं श्रीं श्रीं श्रीमात्रे नमः। ॐ ऐं ह्रीं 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 कामेश्वरी भगवानिनी नित्यनिर्णे पेरुण्णे निवासिनी महावज्रेश्वरी शिवधूते जनिते कुलासुंदरैरत्ये नीलपताके विजये सर्वमङ्गले ज्वालामालिनि चित्रे महानित्ये परमे देवमयी तेजोदेवमयी मनोजदेवमयी कल्याणदेवमयी वासुदेवमयी रत्नदेवमयी श्रीरामानन्दमयी अनिमासिद्धे गरिमासिद्धे गरिमासिद्धे महिमासिद्धे ईशित्वसिद्धे वशीत्वसिद्धे प्राकाम्यसिद्धे भक्तिसिद्धे इच्छासिद्धे प्राप्तिसिद्धे सर्वकामसिद्धे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही माहेन्द्री चामुण्डे महालक्ष्मी सर्वसंक्षापिनी सर्वविद्यापिनी सर्वाकर्षिणी सर्वचित्ताकर्षिणी दैर्याकर्षिणी प्रत्याकर्षिणी नामाकर्षिणी बीजाकर्षिणी आत्माकर्षिणी अमृताकर्षिणी शरीराकर्षिणी सर्वशापकुलचक्रस्वामिनी गुप्तयोगिनी अनङ्गकुसुमे अनङ्गमेकले अनङ्गमदनातुले अनंतरेगे अनंतवेगिनी अनंगाकुशे अनंगमालिनी सर्वसंक्षोभणचक्रस्वामिनी गुप्तधरयोगिनी